जम्मूकश्मीरे ऐदं प्राथम्येन आयोजितानां जनपदविकासपरिषन् निर्वाचनानां कृते मतगणना अद्य विधास्यते। जम्मूकश्मीरे लोकतन्त्रं सुदृढीकर्तुम् एतन्निर्वाचनं महत्त्वपूर्णं विद्यते। सकलेपि देशे नेताजी सुभाषचन्द्र बोस वर्यस्य 25+100तमीं जयन्तीम् आमानयिष्यते। जयन्तीम् उपलक्ष्य नैके कार्यक्रमाः अपि आयोक्ष्यन्ते। कार्यक्रमाणां भव्यायोजनार्थम् उच्चस्तरीयसमितेः संघटनम् अभवत्। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11 वादने दृश्यश्रव्य संवादतंत्र माध्यमेन अलीगढ़ मुस्लिम विश्वविद्यालयस्य शताब्दी समारोहं संबोधयिष्यति। समारोहेऽस्मिन् प्रधानमन्त्रिणा प्रैषपत्रमेकम् अपि प्रकाशयिष्यते। ब्रिटेन देशे कोरोना विषाणोः समुत्पन्न नवस्वरूपम् अभिलक्ष्य केन्द्रशासनेन ब्रिटेन देशार्थं सर्वविध विमानसेवा डिसेम्बर मासस्य 31 दिनाङ्कपर्यन्तं स्थगितीकृता अस्ति। कोरोना महामारीं विरुध्य प्रवर्तते महासंघर्षः। यूरोपीय संघेन सूच्यौषधार्थं फाइजर औषध समवाय प्रदत्ता अनुमतिः। संयुक्त राज्य अमेरिकायाम् अपि सूच्यौषधाभियानं समर्थयितुं राष्ट्रपतिना जो बाइडेनेन स्वीकृतम् एतत् सूच्यौषधम्। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। जम्मूकश्मीरे ऐदं प्राथम्येन आयोजितानां जनपदविकासपरिषन् निर्वाचनानां कृते मतगणना अद्य विधास्यते। जम्मूकश्मीरे लोकतन्त्रं सुदृढीकर्तुम् एतन्निर्वाचनं महत्त्वपूर्णं विद्यते। ध्यानास्पदं तथ्यमिदं यत् केन्द्रशासितप्रदेशे 80+200 निर्वाचनं कतिपयकालात् प्रचलत् आसीत्, यस्मिन् युवजनैः महिलाभिः आधिक्येन सहभागः कृतः। प्रवर्धितशैत्यमध्ये 8 चरणेषु आयोजित अस्मिन् निर्वाचने 12 लक्षमिताः कश्मीरवास्तव्याः स्वमताधिकारस्य प्रयोगं कृतवन्तः। सकलेपि देशे नेताजी सुभाषचन्द्र बोस वर्यस्य 25+100तमीं जयन्तीम् आमानयिष्यते। जयन्तीम् उपलक्ष्य नैके कार्यक्रमाः अपि आयोक्ष्यन्ते। कार्यक्रमाणां भव्यायोजनार्थम् उच्चस्तरीयसमितेः संघटनम् अभवत्। अवसरेऽस्मिन् प्रधानमन्त्रिणा स्वट्वीट् सन्देशे उक्तम्, नेताजी सुभाषचन्द्र बोसस्य पराक्रमात् को न परिचितः। बोसवर्यः विद्वान् सैनिकः कुशलराजनेता चासीत्। वयं शीघ्रमेव तेषां 25+100तमीं जयन्तीम् आमानयिष्यामः। अस्य कृते एका उच्चस्तरीया समितिः संघटिता अस्ति। आगच्छन्तु, जयन्तीं भव्यरीत्या आमानयिष्यामः। संयुक्त राज्य अमेरिकायाः प्राक्तन राष्ट्रपतिना डोनाल्ड ट्रम्पेण प्रधानमन्त्रिणे नरेंद्र मोदिने संयुक्त राज्य अमेरिका भारतयोः रणनीतिक सहयोगवर्धनाय लीजियन ऑफ मेरिट इति सम्मानं प्रदत्तम्। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11 वादने दृश्यश्रव्य संवादतंत्र माध्यमेन अलीगढ़ मुस्लिम विश्वविद्यालयस्य शताब्दी समारोहं संबोधयिष्यति। समारोहेऽस्मिन् प्रधानमन्त्रिणा प्रैषपत्रमेकम् अपि प्रकाशयिष्यते। अत्रावसरे विश्वविद्यालयस्य कुलपतिः केन्द्रीय शिक्षा मंत्री रमेश पोखरियाल निशंकश्च उपस्थितौ भविष्यतः। अलीगढ़ मुस्लिम विश्वविद्यालयः 20+1900तमे वर्षे भारतीय विधान परिषद अधिनियमान्तर्गतं विश्वविद्यालयीय मान्यताम् अध्यगच्छत्। प्रधानमंत्री नरेंद्र मोदी अद्य 20+200तमाब्दीयस्य इंडिया इंटरनेशनल साइंस फेस्टिवल इति भारतान्ताराष्ट्रीय विज्ञानोत्सवस्य शुभारम्भं विधास्यति। उत्सवोऽयम् अद्यारभ्य डिसेम्बर मासस्य 25 दिनाङ्कपर्यन्तं प्रचलिष्यति। आयोजनमाध्यमेन जनेषु सन्देशः प्रसार्यते यत् विज्ञानप्रविधिकारणात् जनजीवनं कियत् सुकरं संवृत्तम् इति। अत्र उत्सवे प्रभुतसंख्यायां छात्राः, शिक्षकाः, शोधार्थिनः, वैज्ञानिकाः, अन्ये च जिज्ञासवः सहभागित्वम् आवहन्ति। विज्ञानप्राविधिकमन्त्रिणा डॉक्टर हर्षवर्धनेन अत्र प्रसंगे उक्तं यत् यदि वर्षोऽयं विज्ञानस्य वर्षः उच्यते तर्हि नात्र कापि अतिशयोक्तिः। न केवलं भारते अपितु विश्वस्मिन्नपि विश्वे विज्ञानदृष्ट्या प्रगतिः जाता। 2020 के वर्ष को
ये साइंस का वर्ष कहूँ या वैज्ञानिकों का वर्ष कहूँ या वैज्ञानिकों की उपलब्धियों का वर्ष कहूँ या ये कहूँ कि द साइंटिफिक कम्युनिटी रियली रोज टू द ओकेजन इन 2020 in spite of COVID and everything, not only in India but all across the world. तो ये कोई अतिशयोक्ति शायद नहीं होगी। प्रधानमंत्री नरेंद्र मोदी वियतनामस्य प्रधानमन्त्रिणा गुयेन जुआन फुकेन सह गतवासरे आकारिते आन्तर्जालिके शिखर समुपवेशने नैकेषु विषयेषु विस्तरतो विचाराणां व्यदधात्। अवसरेऽस्मिन् उभाभ्यां नेतृभ्यां 7 सन्धिपत्राणि हस्ताक्षरैः प्रमाणीकृतानि। अपि च नैकेषु क्षेत्रेषु पारस्परिकसहयोगं विवर्धयितुम् अपि सहमतिः जाता। अत्र वैज्ञानिकानुसन्धान परमाणु नवीकरणीयोर्जा क्षेत्रेभ्यः सन्धिः अभवत्। भारतस्य एक्ट ईस्ट नीत्यन्तु सारि समुपवेशनम् इदं महत्वाधायि सिद्धम्। वियतनाम भारत की एक्ट ईस्ट पॉलिसी का महत्वपूर्ण स्तंभ है और हमारे इंडो पैसिफिक विजन का एक महत्वपूर्ण सहयोगी है। हमारी कॉम्प्रिहेंसिव स्ट्रेटेजिक पार्टनरशिप का दायरा आज बहुत विस्तृत है। हमारे बीच आपसी संपर्क भी तेजी से बढ़ रहे हैं और नए क्षेत्रों में फैल रहे हैं। हम वियतनाम के साथ अपने संबंधों को एक लॉन्ग टर्म और स्ट्रेटेजिक व्यू से देखते हैं। प्रधानमंत्री नरेंद्र मोदी षष्ठम भारत जापान संवाद सम्मेलनं गतवासरे समबोधयत्। तेन सबलं प्रतिपादितं यत् नीतीनां मूलेषु मानवतारक्षणं भवेत्। श्री मोदी अवादीत् यत् नवाचारः मानव शक्तिकरणस्य मुख्याधारः वर्तते। भगवतः बुद्धस्य विचारान् आदर्शान् च अनुपालयितुं तेन समध्यर्थितम्। I would like to propose the creation of a library of all such traditional Buddhist literature and scriptures. We will be happy to create such a facility in India and will provide appropriate resources for it. The library will collect digital copies of all such Buddhist literature from different countries. It will aim to translate them and make them freely available to all monks and scholars of Buddhism. The library will not only be a depository of literature, it will also be a platform for research and dialogue, a true samvad between human beings, between societies, and between man and nature. देशे कोरोना महामारीम् उन्मूलयितुं सूच्यौषध प्रयोग सिद्धता सम्प्रति अन्तिमे चरणे वर्तते। परञ्च ब्रिटेन देशे कोरोना विषाणोः समुत्पन्न नवस्वरूपम् अभिलक्ष्य नूतनं समाह्वानं समुत्पन्नम् अस्ति। स्थितिमिदं समीक्षितुं भारतस्य स्वास्थ्यमन्त्रालयेन गतवासरे एकम् उच्चस्तरीयम् उपवेशनम् आकारितम्। मन्त्रालयेन प्रोक्तं यत् ब्रिटेन देशीय वर्तमानस्थितिकारणात् न किदृग्विधस्यापि भयस्य आवश्यकता विद्यते। भारतीय शासनं स्वनागरिकान् सुरक्षितान् विधातुं सर्वसम्भवोपायान् विधास्यति। अपि च प्रायशः जनवरी मासे भारते सूच्यौषध प्रयोगः प्रारप्स्यते। अत्रान्तरे ब्रिटेन देशे कोरोना विषाणोः समुत्पन्न नवस्वरूपम् अभिलक्ष्य केन्द्रशासनेन ब्रिटेन देशार्थं सर्वविध विमानसेवा डिसेम्बर मासस्य 31 दिनाङ्कपर्यन्तं स्थगितीकृतम् अस्ति। नूतनानां कृषिविधेयकानां सन्दर्भे प्रशासनेन कृषकैः साकं संवादाय नैके प्रयासाः कृताः, परं कृषकाः संवादप्रक्रियाम् आरब्धुम् उद्यताः न सन्ति। अत्रान्तरे केन्द्रप्रशासनेन भाजपादलस्य मुख्यमन्त्रिभिश्च जनाः आश्वस्तीकृताः यत् MSP अर्थात् न्यूनतम समर्थन मूल्यं तु न कथमपि अपाकृतं भविष्यति, नैव च कृष्यापणानि पिनद्धानि भविष्यन्ति। कृषिकल्याणमन्त्रालयस्य सचिवेन कृषकेभ्यः पत्रमेकं विलिखितं यत्र उक्तमस्ति यत् कृषकाः शीघ्रमेव स्वपक्षतः संवादस्य तिथिं सूचयेयुः, येन प्रवर्तमानम् आन्दोलनं समाप्तं भवितुम् अर्हति।
मऊ जनपदे विकासपरियोजनाः समारभ्य उत्तरप्रदेशस्य मुख्यमन्त्रिणा योगिना आदित्यनाथेन अस्मिन् प्रसङ्गे निगदितं यत् केचन जनाः कृषकान् भ्रामयन्ति, परं न्यूनतमसमर्थनमूल्यं समाप्तं न भविष्यति। इन सभी मिलों की जमीनों को बेचने का काम कर रही थी, मिलों को बंद करती थी, नौजवानों को बेरोजगार करती थी और फिर एक एक करके जब ये कारखाने बंद होते थे फिर उनकी जमीनों को नीलाम करने का कार्य औने पौने दाम पर करती थी। हमारी सरकारों ने बंद चीनी मिलों को बंद यानी बेचने का काम नहीं किया, बल्कि फिर से कोविड-19 के दौरान भी हमने चीनी मिलों को चलाया है, क्योंकि ये हमारे किसानों के हितों में है। और भाइयों बहनों, किसानों के लिए तो पिछले 6 वर्षों के दौरान प्रधानमंत्री मोदी जी के नेतृत्व में जितना कार्य हुआ है वो अविस्मरणीय है, अभिनंदनीय है। कोरोना महामारीं विरुध्य प्रवर्तते महासंघर्षः। यूरोपीय संघेन सूच्यौषधार्थं फाइजर औषधसमवायस्य प्रदत्ता अनुमतिः। संयुक्तराज्यामेरिकायाम् अपि सूच्यौषधाभियानं समर्थयितुं राष्ट्रपतिना जो बाइडेनेन स्वीकृतम् एतत् सूच्यौषधम्। वार्तासंस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्। भीम ऐप का प्रयोग करके हम अपने नगद लेन